को नरकः परवशता किं सौख्यं सर्वसंगविरतिर्या किं साध्यं भूतहितं प्रियं च किं प्राणिनां असवः को नरकः परवशता किं सौख्यं सर्वसंगविरतिर्या किं साध्यं भूतहितं किं साध्यं भूतहितं प्रियं च किं प्राणिनामसवः को नर्थफलः मानः का सुखदा साधुजनमैत्री सर्वव्यसनविनाशे को दक्षः सर्वदा त्यागी को नर्थफलो मानः का सुखदा साधुजनमैत्री सर्वव्यसनविनाशे को दक्षः सर्वदा त्यागी को नरकः परवशता किं सौख्यं सर्वसंगविरतिर्या किं साध्यं भूतहितं प्रियं च किं प्राणिनामसवः को नर्थफलो मानः का सुखदा साधुजनमैत्री सर्वव्यसनविनाशे को दक्षः सर्वदा त्यागी।